भामति एतद्यजुर्वेदगिरो योधीते ओमित्यग्रे व्याहरेत् नम इति वचात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति सर्वमायुरेति विन्धते प्राजापत्यं राजस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति एवं वेद एतत्सामवेदशिरो योधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकारमुकारमकार इति तानेकदा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदम्बरं पुण्डरीकं विज्ञानघनं तस्मात् तटिदाभमात्रं ब्रह्मण्यो देवकीपुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारणरूपमकारपरब्रह्मो एतदधर्वशिरो योधीते प्रातरधीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति सायं प्रातरधीयानः पापो पापो भवति माध्यन्दिनमादित्याभिमुखो धीयानः पञ्चपातकोपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां ममावह जातवेदो लक्ष्मीं धनपदामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणम् अश्वपूर्वां रथमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीनुजुरां तां सुदोऽस्मितां हिरण्यप्राकारामात्रां ज्वलन्तीं धृतां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्महेनस्य तां मां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पति स्तव वृक्षोदबिल्वः तस्य फलानि तपसा नृतन्तु मायान्तरायाश्च भाग्या